ତ ହାଏ ସମସ୍ତଙ୍କୁ ମୋର ଜୁହାର। ଆପଣମାନେ କେନ୍ତା ଅଛନ୍? ଆଶା କରୁଛେ ବହୁତ ଭଲ ଥିବେ। ତ ଏଇଟା ଲାଇଟ୍ ନେଇ ଥାଇ, ତ ଲାଇଟ୍ ପଲେଇ ଯାଇଥିଲା। ତ ଏଇଟା ଆମ ଘରେ ଆଜି ପୂଜାଟେ କରୁଛୁଁ। ତ ଏନ ରିଧି ଆଇଲା ଆରୁ ଫୁଲ ପାଖରେ ବସି ପଡ଼ିଛେ, ମନା କଲେ ବି ନେଇ ମାନବା। ମୁଇଁ ଏଇଟା ନେଇ ଆସିଛେ ଲିଆ ମାନେ ପାଗମି ଗୁଡ଼ରେ ବୋଲି। ଆପଣମାନେ କେନ୍ତା? ତ ମୋର ଛୁଆ ତ ଆଉ ନେଇ ନ ଜାନ୍ତ ଯେ ଏତେ ଦୁଷ୍ଟ ହଉଛି ଯେ କୁହନି। ଲଡୁ ଆପଣମାନେ କେନ୍ତା ଅଛନ୍? ଆଶା ତ ଦେଖନ୍, ଫାଷ୍ଟରୁ ଲାଷ୍ଟ ତକ ଆଉ ଏନ୍ଜୟ କରନ୍। ତ ଏଇଥର ଦେଖ, କୁହଲାନି କୁହଲା କୁହଲା। କେଟା ମା? ଗୁଡ଼ ଗୁଡ଼ ଗୋ ଗୁଡ଼। ନା ପୁରା ଉତି ଆଇସିନ, ଉତି ଆଇଲେ ସିନା ଲଡୁ ବନେଇ ହେବା, ନି ହେଲେ ନି ବନେଇ ହେ। ଆଉ ଟିକେ କାଟିଦେ। ନା, ମୁଁ କାଟିବି, ମୁଁ କାଟିବି। ଅଛି ତା ଟିକେ ଇ ବାଟଟା ମାନେ ଅଛି ତା। କେନ୍ ବାଟ? ହେଁ। ବାଟ ବୋଲେ? କ୍ୟା ବାଟଟା ବେଲେ ସେ ଗୁଡ଼ା ଗୁଡ଼ା ଅଛି, ତାକୁ ଗୁଡ଼ ନେଇ ବିଲଲା ତା ବନା କରି କର। ଆପଣମାନେ ଦେଖ। ହେଲାନ କି ନେଇ ଯେ ବତର ବତର ହେଲାନ। ଗିନା ଟିକେ ଆନୁ। ଜାଣିଛୁ ରଗ, ମୁଇଁ ଆନବି ନ। ହେତିରେ ନି କରନ୍, ଗିନା ନେ କରସନ୍, ଗିନାରେ କରସନ୍। ବିଲ୍ଲା ନାଇଁ ଆଉ ର ଘାଟସି ଟିକେ। ଗିନା ଟିକେ ଦେখ, ବିଲନା ନା କେନ୍ତା ଯେ। ସେ ଆଉ ଗୋଟେ ଛୋଟ ଗିନା ଆନ ଗୋ, ହେ ଗିନା ନେ ନେଇ ହେ। ନି ହେତା ରେ ମା, ନି ହେତା। ଘୁଚୁ, ତୁଇ ଘୁଚୁ। ମୋର ଶାଢ଼ୀ କେ ମାଡ଼ି ପକୁଛୁ ରେ। ଘାଟି କହୁଛି ସେଟା ହେବା କେଁ ହୋ। ଏ ର ରେ ର ରେ, ହେଲା ନା କି ନେଇ ଯେ? ର ର ର ର, ହେପଲ ବସି ଯାଉଛି ନ ଆଉ। ଏ ଆନିଛେ ନା। ଘୁଚୁ ନା, ଘୁଚୁ ନା, ହେବା ନା, ହେବା ନା, ଘୁଚୁ, ସାଇଟ୍ ଯା। ଖନା ଘୁଚୁ, ଖନା ଘୁଚୁ। ଖାଇବୁ? ମନ ଲାଗୁଛି। ଏ ମା, ପୂଜା ସାରିଲେ ଖାଇବୁ। ମନ ଲାଗଲେ ବି ନି ଖୋ। ହଁ, এটা ପୂଜାଟା ମାନେ ଏଟା ନାଇଁ କରନ କହୁଛେ କି ନାଇଁ? ମନ ଲାଗୁଛି। ମନ ଲାଗୁଛି, କଣ୍ଟ୍ରୋଲ କର ତୋର ମନ କେ ଟିକେ, ବୁଝିଲୁ? ଏ ପୂଜା କର, ମୁଁ ତାପଛି ଖାଇବୁ। ନାଇଁ, ମନ ଲାଗୁଛି। ମନ ଲାଗୁଛି ବେଲେ ତୁଇ ତ ହେଲକ ବେଟି ବେଟି ଖୁଛି ଆରେ। ତୁଇ ହେବାଟ ପଲା, ମନ ଲାଗୁଛି ବେଲେ ପଲା। ଟିକେ ରଖି ଦେ ଏଟାକେ ଅଲଗେ। ଏନ୍ତା ଖୋଲି। ଶିଖୁଛୁ ନା ଅଭ୍ୟାସ କରୁଛୁ? ପେନ୍ ନେଇ ଇଏ। ଜଲ୍ଦି ଜଲ୍ଦି କର। ଆନା ଡୋସେ ଡୋସା ହେସୁ ରେ ମୋର ମା। ଥେବନି ଗା, ଥେବନି। ଯା, କ୍ୟା ଖାଇବୁ ଯା, ଦୁର୍ଗା ଦୁର୍ଗା ଶୋଇଛନ୍ ଯା। ହେଟା ଭେ ବାନ୍ଧି ସାର। ସଡ଼ି ହଇ ଗୋ, ଠୋଟେ ଦେବି। ହେ ଢୁଲୁ କରି ସାର, ତାର ଖେବ ଗା ଅନଗ। ମକେ ତାବନି କା ଅଙ୍ଗୁଲ କି କ୍ୟା ତାବନି କା। ଏ ଅନଗ। ଭୋଗ ଦେଲେ ମୁଇଁ ନି ଖାଏ। ଭୋଗ ଦେଲେ ଘୁଚୁରେ ରେଦି ହାତ ଘୁଚା। ଭୋଗ ଦେଲେ ତ ଫି ଦେବି, ଫି ଦାୱାନି ଗୋ ତାକେ। ବାବା ଯେନ୍ତା ଫିକ୍ସ, ମୁଇଁ ବି ସେନ୍ତା ଫିବି। ତୋର ବାପା ଫିକ୍ସି। ଭୋଗ କେଉ ଟିକେ ବି ଫିକି ଦେବି। ଆମ ବାବା ଯେନ୍ତା ଫିକ୍ସ, ତ ମୁଇଁ ବି ସେନ୍ତା ଫିବି। ଏ ଦେହ ଢୁଲୁ କର, ତାର ଖେବୁ ଅନଗର। पूजायां स्थापयामि, तत्र नमस्कारं करोमि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, अर्घ्यं समर्पयामि, अर्घ्यं समर्पयामि, चन्दनं महामुद्रा पाद्यं। नमो नारायण, गन्धो नमः। चौन डिग्री दियो गन्धद्वार। स्थापयामि तत नमस्कारं करोमि। नारायणं नमस्कृत्य नचिं नरोत्तमः देवीं सरस्वती व्यासं ततो जयमुद्रयति। ईक्षणं वीक्षणं सावधेन मुद्रामृतं किं पठति। नारायणं नमस्कृत्य नचिं नरोत्तमः देवीं सरस्वती व्यासं ततो जयमुद्रयति। ईक्षणं वीक्षणं सावधेन मुद्रा अमृतं महामुद्रा परं कृणानि प्राणाय स्वाहा व्यानाय स्वाहा समनाय स्वाहा तथा विद्यं अमृतं महामुद्रा। नमो नारायणं नमस्कृत्य नचिव नरोत्तम देवीं सरस्वती व्यासं ततो जयमुद्रयति महामुद्रा। नमो नारायणं नमस्कृत्य नचिव नरोत्तम देवीं सरस्वती व्यासं ततो जयमुद्रयति। क्षणं वीक्षणं सामुधेन मुद्रामृतं महामुद्रा परं गणानि प्राणाय स्वाहा व्यानाय स्वाहा समनाय स्वाहा तथा नैवेद्यं अमृतं जयति। नारायणं नमस्कृत्य नचिव नरोत्तम भगवान प्रभु दधिवा देवताभ्यो संतुष्टं नवग्रह देवताभ्यो आसन नमः। नवग्रह देवताभ्यो आसन नमः। नवग्रह देवताभ्यो आसन आसन देव। नवग्रह देवताभ्यो आसन नमः। नवग्रह देवताभ्यो आसन तथा नैवेद्यमृतं महामुद्रा। नमः। তোমার মামু আছে? হ্যাঁ, মামু নেই না গো। না ধরো। শত্রুঘ্ন। শত্রুঘ্ন। শত্রুঘ্ন নামা কুম্ভ রাশি তথা দানা বসিতি ভুবম গ্রহ জোল মামু চিন্তাবি অজা না জানছো? অজা নাগমুন্দিয়া। হ্যাঁ, नागमुंदिया नामा गीते बिछा राशि तथा दाना बसिति भुवम ग्रह जोग नहीं भगवान पितामह पर पितामह बंधु भगवान प्रभु पितृदेवता प्रभु घर माता पिता सुख संतोष घर देवी देवता माता पिता समस्त लोग मंगल कामना प्रभु धर्म शनि मेला पंचामृति स्नान पंचामृति स्नान पंचाम यथा नैवेद्यम अमृतं महामुद्रानं नारायण फूल दी जाती। नारायणं नमस्कृत्य नारायणं नमस्कृत्य शिव नरोत्तम देवीं सरस्वती व्यासं पितृदेवताभ्यो नमस्ते नमो नमः। हे भगवान को पितृ प्रभु पाद्यम पितृदेवताभ्यो पाद्यम समर्पयामि अर्घ्यं समर्पयामि चंदनं विलेपयामि धूपं स्वाहा दीपं दर्शयामि नैवेद्यं निवेदयामि नैवेद्यं निवेद भुक्कन भगवान प्रभु पितृदेवताभ्यो शांति देव शांति राप शांति राप शांति तथा नैवेद्यम अमृतं महामुद्रा पितृदेवताभ्यो नमस्ते नमो नमः। नारायणं नमस्ते समर्पण नारायण पितृपा खावा लागि पितृ महामुद्रा नारायणं लुडु लुडु खोइ नारायणं नमस्ते नारायणं नमस्ते नरोत्तमः देवीं सरस्वती व्यासं ततो जयमुद्रयति। पितृदेवता पहा भगवान प्रभु पितृ महामुद्रा नारायणं नमस्कृत्य नचिव नरोत्तमः पहा बल महामुद्रा नारायणं नमस्कृत्य नचिव नरोत्तमः शनिश्चराय विद्महि शनिश्चराय चल पका है शनिश्चराय धीमहि तन्नो शनिं प्रचोदयात्। शनि महाग्रहाय सन्तु महामुद्रा पाद्यं समर्पयामि अर्घ्यं समर्पयामि आसन नमः आसनं पादासन नमः आवाहनं संस्थापनम अगुणं धेनु मुद्रा महामुद्रा परम कणानि प्राणाय स्वाहा व्यानाय स्वाहा। हे भगवान प्रभु आसन ग्रहण भगवान प्रभु पाद्यं शनि राहु केतुभ्यो आसन नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि चंदनं विलेपयामि धूपं स्वाहा गंगाजले स्नानः गंगाजले स्नान नमः। शनिश्चराय विद्महि सूर्यपुत्राय धीमहि तन्नो शनिं प्रचोदयात्। शनि महाग्रहाय नमस्ते नमो नमः। गंधोन्नम पाद्यं समर्पयामि अर्घ्यं समर्पयामि चंदनं गंधद्वारा ध्वाधुसा नित्यपृष्ठाकरीषण ईश्वरी सर्वभूतानां त्वामेव पतिसं गंधो नमः पुष्पं समर्पयामि दीपं दर्शयामि नैवेद्यं निवेदयामि तत् नमस्कारं करोमि। महामुद्रा नमो नारायणं नमस्कृत्य नचिव हे भगवान शनि बोलो शनि महाराज की जय। शनिश्चराय विद्महे सूर्यपुत्राय धीमहि तन्नो शनिं प्रचोदयात्। शनि महाग्रहाय पूजायामि स्थापयामि तत् नमस्कारं करोमि। शनि राहु केतुभ्यो पाद्यं महामुद्रा नमो नारायण नमस्कृत्य नचिव जगन्नाथ जगन्नाथ स्वामी लिख दिया आसन दिया जगन्नाथ देवताभ्यो इति दिया नमो जगन्नाथाय हे भगवान प्रभु जगन्नाथ स्वामी नयन पथगामी भवतु मे पाद्यं समर्पयामि चल पकड़ पाद्यं समर्पयामि अर्घ्यं समर्पयामि चंदनं विलेपयामि चंदन दियो पुष्पं समर्पयामि दीपं दर्शयामि दीपं नरोत्तम भगवान प्रभु जगन्नाथ स्वामी नयन पथगामी महामुद्रा नमो नारायणं नमस्कृत्यं नचिव नरोत्तमः देवीं सरस्वती व्यासं ततो जयमुद्रयति। ईक्षणं वीक्षणं चामुं धेनु मुद्रा अमृतं महामुद्रा परम कणानि प्राणाय स्वाहा व्यानाय तथा नैवेद्यं अमृतं महामुद्रा। हे भगवान प्रभु आदिशक्ति पृथ्वी माता प्रभु गायत्री अछन् आसन दे आसन नमः गन्धाणि फुल्य पुष्पं नमः दीपं दर्शयामि दीपं चलन चलन ना फुल्य। वनस्पति रसो दिव्य हे भगवान प्रभु यथा नैवेद्यम अमृत महामुद्रा हे माँ आदि शक्ति आदि माता प्रभु माँ जगत जो शक्ति गायत्री प्रभु यथा नैवेद्यम अमृत महामुद्रा नम नारायणम नमस्कृतिं नचिव नरोत्तम देवीं सरस्वती व्यासं ततो ये मुद्रयति क्षणं वीक्षणं चामु धेन मुद्रा अमृतं महामुद्रा দিয়ে আমাকে থালি দেবে নারায়ণম নম শিব জনার কেন আছে কি প্রথম রহি জমে হাসন आसनं पादासनं नमः हे भगवान् नम त्र्यम्बकं यजामहि सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्ष्य नमः शिवाय च पाद्यं समर्पयामि अर्घ्यं समर्पयामि चन्दनं विलेपयामि धूपं स्वाहा दीपं दर्शयामि फुल्य सिन्दूर गन्धसिन्दूरं विलेपनं गन्धाढीह सुमनः अर्घ्यं सर्वदेवानां गन्धो नमः पुष्पं समर्पयामि दीपं दर्शयामि नैवेद्यं निवेदयामि तत् नमस्कारं करोमि नमः शिवाय च पुष्पं समर्पयामि तो पुष्पं समर्पयामि दीपं दर्शनं त्र्यम्बकं यजामहि सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मोक्ष्य नमः शिवाय च भगवान् प्रभु महामुदा त्र्यम्बक महादेवाय धीमहि तन्नो रुद्रं प्रचोदयात्। हे भगवान प्रभु शिव प्रभु महामुद्रानु नारायण बोलो उमापति महादेव की जय, बजरंग बली हनुमान की जय, महामुद्रा आदि कंद भगवान की जय, जगन्नाथ स्वामी की जय। थाली दे शनि राहु केतु अम्बे ठ्याउट शनि राहु केतु अम्बे अटु तीनि जन कर्मदाता बोल कर्मदाता कर्मदाता बोलन्ति तु मंकु सर्वजन भक्तंकार मनस्कामना भक्तंकार मनस्कामना कर हे पुराण। পানি পবিত্র ছিল অপবিত্র পবিত্র বম সর্ববৈষ্ণবগতোপি সে পাখি তো লক্ষ্মী ওজন পাখি महालक्ष्मी विद्महे विष्णु प्रियाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मी नमः पकड़ दो हां महालक्ष्मी विद्महे पकड़ दियो महालक्ष्मी तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मी नमः नमस्ते सुमहामाई भैया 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 महालक्ष्मी नमस्ते आदि लक्ष्मी अपवित्र पवित्रो वं सर्ववैस्तं गतोऽपि वा जस्मदीत पुण्डरीकाक्षं सभायं भयन्त्रं शुचिः देवी देवता की जय। पूजा हो नमः सरस्वती माता पाद्यं पाद्यं समर्पयामि अर्घ्यं समर्पयामि चन्दनं विलेपयामि धूपं स्वाहा दीपं दर्शयामि नैवेद्यं निवेदयामि तत् नमस्कारं करोमि। ॐ भूर् ॐ भुवः ॐ स्वाहा ॐ महा ॐ तपः ॐ जनः ॐ स्वस्ति नो इन्द्रो विश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नोष्टिनेमिः। सरस्वती माताभिवासं नमः आसनं पुरन्दम सारहार्धवला जास्वित पद्माश्रम धरे देव। नमः शनिश्चराय नमः शनिश्चराय नमः शनिश्चराय प्रभु बोलो शनि महाग्रहाय शनिश्चराय विद्महि सूर्यपुत्राय धीमहि तन्नो शनि बोलो शनि महाराज की जय। विराजमान करो भगवान प्रभु शनि महाग्रहाय नमस्ते नमो नमः शनिश्चराय विद्महि सूर्यपुत्राय धीमहि तन्नो शनि प्रचोदयात्। शनि महाग्रहाय नमस्ते नमो नमः नमो नारायणं नमस्कृत्यं नचिवते मामा रांधुना बेलहबा भोगे जी मामा हां टाइम टा हिगला पूरा आराम रे घंटा घंटा भाषा के नहीं नहीं कुरा नहीं है नहीं हमरा टेलीफोन रांधुना नारायण सते नारायणं नमस्कृत्य शिव नरोत्तम ईक्षणं वीक्षणं चावं धेनुमुदति शिवनि मटके देवदेश नारायणं नमस्कृत्य शिव नरोत्तम देवीं सरस्वती व्यासं ततो जयमुद्रयति ईक्षणं वीक्षणं चावं धेनुमुद्रामृतं महामुद्रा परम कणानि तथा नैवेद्यं पूर्ण हो नवर शांति कर भगवान को सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुर्भाग भवेत्। बोलो शनि महाराज की जय। नहीं সেটা বটিতে ভিতরে সময় দিও লগে দিও। হ্যাঁ সেটা আজ আর ব্যবহার করা যাবে সেটা জানবি মেরে তোমারটা বলি হিন্দি কি হ্যাঁ জানা পড়বা না জানি হবো কি জানি জানা পড়ে না। ହଁ, ଗୁଡ଼ି ପକେଇବନି, ଦେଖ ସେ ପ୍ରସାଦ ହେଲା। ତ ରଡ଼ସନ୍ ଯେ କେତେ ହୋ। ଖାଇ ହାତେ ବନା ଅଛି ନା ବୋଲ। ପିଅ ଆଜୁ। ଏତେ ନା ଅଛି। আমাকে জল জল দে, মুখে।